जजागतो दूरमुदयति दैवन्ततु सुतजतधैवैति दूरङ्गमञ्ज्योतिखाञ्ज्योतिरेकं तन्मे मनः शिवसङ्कल्पस्तो चेन कर्माण्यपशो मनीषिणो यज्ञे कृणवन्ति विदधे कुधीराः जतपूर्वं चक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पस्तो च प्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरमृतं प्रयासो यस्मान्नरिते किंचन कर्म क्रियते तन्मे मनः शिवसङ्कल्पस्तो च प्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरमृतं प्रयासो यस्मान्नरिते किंचन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तो जेनेदं भूतं भुवनं भविष्यत्परिगृहे तमभृतेन सर्वं जेन जगस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तो जस्मिन् वृचः सामजो गुंखि जस्मिन् प्रतिष्ठिता रथनाभा विपाराः जस्मिन् स्थितगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारधिरस्वानिव जन्मनुज्ञाने नीयते द्वेषुभिर्वाचिन इव हृदप्रतिष्ठं जदजिरञ्जविष्टं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ओं सहस्रशीर्घः पुरुषः सहस्राक्षः सहस्रपातः स भूमिगुं सर्वतुश्रुतवाक्यतिष्ठदशाङ्गुलं पुरुष एवेदगुं सर्वं जद्भूतं च भाव्यं उतामृततपस्ये सा नो जदन्नेनातिरोहति एतावानश्च महिमातो जायाश्च पुरुषः पादोस्य विश्वाभूतानि त्रिपादस्यामृतं देवे त्रिपादोर्भवदत्पुरुषः पादोस्येह भवत्पुनः ततो विग्वन्दग्रामत्सासनानसने अवे ततो विराट जायत विराजो अधिपुरुषः स जातो अत्यरिचतपश्चाद्भूमि मधो पुरः तस्माद्जिज्ञासरोतः संवृतं विकदाचम् वसोस्ता सगले वायव्यानारण्याग्राम्याश्च जे तस्माद्जिज्ञासरोतरिचः सामान्यग्निरे छन्दागुंसि तस्मादजायत तस्मादस्मा अजायन्त जे केचो भयादतः गावो हयग्निरे तस्मात् जाता अजावयः तं यज्ञं वरैकपुरुखं जातं गतः तेन देवा अयजन्त साध्यानिकयस्य जे जद्पुरुखं व्यददोः कतिधाप्यकल्पयन्न मुखं किमस्यासेत् किं बाहो किमोरो पादा उचेते ब्राह्मणो समुखमासेत् बाहुराजन्यः कृतः ऊरु तदस्य तद्वयस्यः पद्याङ्गुं शूद्रो अजायत चन्द्रमा मनसो जातस्तिक्षोः सूर्यो अजायत श्रोत्रात्माश्च प्राणस्य मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शेष्णोद्योः समवर्तत पद्भ्यां भूमृतः श्रोत्रां तथा लोकान् अकल्पयन्न चतुर्पुरुषेण हविखा देवा जिज्ञमतनवत वसन्तोऽस्यासेद्दाचङ्क्रेग्मैर्मः शरद्धवेः सप्तास्यासन् परिधस्त्रिः सतसमिदः कृताः देवा जिज्ञयन्तन्वानाम् अवदनन् पुरुषं पशुं मा जिज्ञे निग्धमयजं तदेवास्तानि धर्माणि प्रथमान्याम् सन्नो ते हनाकं महिमानः सचन्तचित्रपूर्वे साध्याः सन्ति देवाः अद्यः संवृतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताग्रे तस्य तुष्टापि तदद्रूपमेति तन्मर्तस्य देवत्वमा जानमग्रे वेदाहमेतं पुरुषं महान्तमादि च वर्णन्तमसः परस्तात् तमेव विद्वात् मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिशरदिगर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धेरास्तस्मिन् तत्त्रिभुवना निविश्वाचो देवेभ्य आदपतिजो देवानां पुरोहितः पूर्वोचो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचां ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन्न जस्वेवां ब्राह्मणो विद्यातस्य देवा असन्वसे श्रीश्चते लक्ष्मीशवत्यां बहुरात्रे पार्श्वे नक्षत्राणि रूपमग्नो व्यातं मास्नन्निघाणां मुम्बैघाणां सर्वलोकं मैघाणां हरिः ओं आशुः शिशानो बिगभो न भीमो घनाघनः शोभणशरगणीनां संक्रन्दनो निमिष एकवीरः शतगुंशेन अजयत्सा कमिन्द्रः संक्रन्दनेन निमिषेण जिष्णुना युद्गारेण दुःशवनेन दृष्णुना तदिन्द्रेण जयत तत्सहत्वं जुधो नरैकुवस्ते न वृघ्नासैकुवस्ते है सनिखङ्गिर्वसे सगुं सृष्टा सयुध इन्द्रो गणेन सगुं सृष्टजित्सोमपाबाहो सर्वधन्वा प्रतिहिताभिरस्ता बृहस्पते परिधीयारथेन रक्षोः निद्रामपबाधमानः